व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अमलानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य चतुर्थाध्यायस्य प्रथमपादस्य व्याख्यानं प्रचलति। अद्य उदीचामीय इति सूत्रात् आरभ्य अपत्यं पौत्रप्रभृतिगोत्रम् इति यावत् यानि सूत्राणि महाभाष्ये सन्ति तेषां व्याख्यानं भवति। पूर्वं काशिका दृष्ट्या विचारः, अनन्तरं भाष्यदृष्ट्या विचारः इति सरणी भवति व्याख्यानस्य। यथा अत्र विचार्यते, उदीचामीय इति सूत्रे इतः पूर्वं तत्र कुर्वादिभ्यो ण्यः इति सूत्रेण ण्यौ प्रत्ययस्य विधानं भवति। अनन्तरं सूत्रं वर्तते सेनान्तलक्षणकारिभ्यश्च। तेन सेनान्तशब्दात् लक्षणशब्दात् एवमेव तत्र कार्यवाचकाशब्दात् अत्र ण्यौ प्रत्ययस्य विधानं भवति। किन्तु उदीचां मते ण्यौ प्रत्ययस्य स्थाने इय प्रत्ययस्य विधानम् उदीचामीय इति सूत्रेण क्रियते। अतएव एतस्य सूत्रस्य अर्थः भवति सेनान्तलक्षणकारिभ्यः अपत्ये इय प्रत्ययः भवति उदीचां मतेन। अर्थात् सेनान्तशब्दात्, लक्षणशब्दात्, कार्यवाचकाशब्दात् अपत्येऽर्थे इय प्रत्ययः भवति उदीचां मतेन। यदा अत्र सेनान्तशब्दः भवति करिसेना हरिसेना, अत्र करिसेनायाः तत्र अपत्यं कारिषेणिः, हरिसेनायाः अपत्यं हारिषेणिः इति रूपं निष्पद्यते। एवं लक्षणस्य अपत्यं लाक्षणिः इति भवति। अत्र कार्यवाचकः शब्दः भवति तन्तुवायशब्दः, कुम्भकारशब्दः। तो तन्तुवायस्य अपत्यं पुमान् तान्तु वायुः, कुम्भकारस्य अपत्यं पुमान् कौम्भकारी एवं रूपेण एतानि उदाहरणानि अत्र दत्तानि सन्ति। वचन सामर्थ्यात् प्रत्यय समावेशे लब्धे आचार्यग्रहणं वैचित्र्यार्थम् अत्र वर्तते। अत्र उदीचामि इति शास्त्रवचनादेव अत्र कार्यं स्यात्। अत्र उदीचाम् इति ग्रहणं यद्वर्तते चेत् उदीचाम् आचार्याणां तत्र आचार्यग्रहणम् अत्र वैचित्र्यार्थं नाम एतस्य तात्पर्यं भवति। वैचित्र्यार्थम् इत्यस्य तत्र सम्मानार्थं तस्य शब्दस्य विषये तथा दर्शनार्थमेव एवं रूपेण अत्र एतस्य स्वरूपम् अस्ति इति भाष्यकारस्य आशयः। अत्र वैचित्र्यं नाम ग्रंथाधिक्यात् अर्थाधिक्यं भवति इति एतस्य तात्पर्यं जायते। अत्र तक्षण शब्दः शिवादिगणे पठितः वर्तते। तत्रापि अण् प्राप्तः अनेन तत्र इय प्रत्ययः एवं क्षम्यतां अत्र शिवादिगण पठितेन अण् प्रत्ययेन अत्र इ इत्यस्य बाधा भवति। अतः अत्र ण्यौ प्रत्यय, किन्तु ण्यौ प्रत्ययस्य बाधा न भवति। अतः अत्र तक्षण इति शब्दे अण् प्रत्ययोऽपि भवति, ण्यौ प्रत्ययो भवति। तेन तक्षणः अपत्यं ताक्षणः अण् प्रत्यये सति ण्यौ प्रत्यये ताक्षण्यः इति रूपं भवति। इत्थम् एतस्य व्याख्यानं
उदाचीमिति सूत्रस्य काशिका ग्रन्थे समायातम्। भाष्यकारस्तावत् एतस्मिन् सूत्रे तत्र एवमेव अत्र विचारयति तक्षण शब्द विषये एव। उदीचामीय विधौ तक्षणोः अणवचनम्। उदीचां तत्र उदीचाम् आचार्याणां मतेन ईय प्रत्यय विधान प्रसंगे तक्षणः अणवचनं करणीयम्, अर्थात् तक्षण शब्दात् अण प्रत्ययस्य विधानं करणीयम्, ईय प्रत्ययस्य विधानं न करणीयम् इति भाष्याशयः। उदीचाम् ईय विधौ तक्षणः अण वक्तव्यः, तेन ताक्षणः इति रूपस्य सिद्धिः स्यात्। ताक्षणः इत्यत्र शपूर्वहान् धृतराज्ञामणि इति सूत्रेण अकारस्य लोपः भवति यत्र अण् प्रत्यये परे। एवं अत्र तत्र तात्पर्यं भवति यदि पुनः अयं तक्षण शब्दः शिवादिषु पठ्येत, अत्र प्रश्नः भवति। अत्र पृथक्तया अण् प्रत्ययस्य विधानस्य परिकल्पनापेक्षया शिवादिगणे तस्य पाठं मत्वा शिवादिभ्यो अणिति सूत्रेणैव अत्र अण् सिद्धः भवति, न ताक्षणः इति रूपसिद्धेत। पृथक्तया अण् कथनस्य आवश्यकता नास्ति। उच्यते शिवादिचेत् ण्यौ विधि, शिवादिचेत् ण्यौ विधेयः ताक्षण्यः, शिवादिचेत् तत्र ण्यौ प्रत्ययस्य विधानं भवति, न ताक्षण्यः इत्यपि स्यात्। उच्यते सिद्धं तु दीचां वा ण्यौ वचनात्, अर्थात् एतत् सिद्धं कथम् उदीचां वा ण्यौ वचनात्। उदीचाम् अत्र ण्यौ विधानं विकल्पेन भवति। एकस्मिन् पक्षे ण्यौ प्रत्ययः तेन ताक्षण्यः इति रूपं भवति। अभावपक्षे शिवादिभ्यो इति अण् प्रत्ययः तेन ताक्षणः इति रूपं भवति। उदीचां वा ण्यौ भवति इति ण्येन मुक्तः यतः प्राप्नोति स ततो भवति, एवं रूपेण ताक्षण्यः इत्यस्यापि सिद्धिः ण्यौ प्रत्यये कृते स्यात्। अण् प्रत्ययस्य ताक्षणः इति रूपं सिद्ध्यात्। उभयस्य रूपस्य उभयोः रूपयोः अनया रीत्या एव सिद्धस्य सत्वात् पुनः अत्र पृथक्तया अणवचनस्य कथनस्य आवश्यकता नास्ति इति प्रमाणितवान् भाष्यकारः एतस्मिन् भाष्यव्याख्याने। अग्रे सूत्रं वर्तते कौसल्यकर्मार्याभ्यां च इति सूत्रविषये। अत्र काशिकाकारः कथयति कौशल्यशब्दात् कर्मार्यशब्दात् अपत्ये अर्थे फिञ् प्रत्ययः भवति। अयं फिञ् प्रत्ययः ईय प्रत्ययस्य अपवादः, तेन कोसलस्य अपत्यं पुमान् कौशल्यानि कर्मारस्य अपत्यं पुमान् कारमायिणी। अत्र यः ईय प्रत्ययः भवति अत्र कौशल शब्दादेव भवति, कर्मार शब्दादेव भवति। अतएव अत्र तत्र काशिकाकारः कथित परम प्रकृतेरेव अयं प्रत्ययः इष्यते, कौशलस्य अपत्यं कर्मारस्य अपत्यं। तर्हि कथम् अत्र रूपसिद्धिः स्यात्? यतः कौशल्यायिनी इति वर्तते। अत्र यकारः कथम् आगेत्? अन्य तत्र कौशलस्य अपत्यं इति विग्रहे अत्र फिञ् प्रत्यये कृते सति कौसलायनिः कार्मारायणिः इति रूपं स्यात्। कौशल्यायिनिः कार्मार्यायणिः इति रूपस्य सिद्धिः कथं स्यात् इति प्रश्नः। तदा उच्यते प्रत्यय संयोगेन तु प्रकृति रूपं निपात्यते। अर्थात् अत्र यथा अत्र प्रत्ययः भवति, अत्र फिञ् प्रत्ययः तथैव कौशलस्य स्थाने कौशल्य इति, कर्मारस्य स्थाने कार्मार्य इति निपातनमपि जायते। तेन कौशल्यायिनिः कार्मार्यायिनिः इति रूपसिद्धिः स्यात्, न कश्चन दोषः। तथा च स्मृत्यन्तरम्, अर्थात् स्मृत्यन्तरं सूत्रान्तरम् अपि वर्तते। दगु कौशल कर्मारच्छाग वृषाणां युडवादिष्टस्य, युडवा आदिष्टस्य, आदिष्टस्य अत्र युड इति आगमः भवति। अर्थात् यथा फिञ् भवति तथैव युड इति आगमः भवति तत्र प्रत्ययस्य। तेन आदित्वात् यकारः एव भवति। यदा अत्र दगु शब्दात् अत्र फिञ् प्रत्यये अथ च युडागमे सति दागु आयन इत्यवस्थायां युडागमे दागु य आयनि इति भवति। अत्र ओर्गुणः इति गुणे कृते दागव्यायिनी इति भवति। एवं कौशल्यायिनी कार्मार्यायिनी छाग्यायिनी वार्ष्यायिनी एतानि उदाहरणानि एवं रीत्या अत्र सिद्ध्यन्ति। इत्थं तत्र काशिकाकारेण अत्र एतत् सूत्रं व्याख्यातं। भगवान् भाष्यकारः तस्मिन् विषये वदति
कौसल्यकर्मार्याभ्यां च इति विषये किमिदं कौसल्यकर्मार्ययोः विकृतयोः ग्रहणं क्रियते। अत्र कौशल इति शब्दस्य कर्मार्य इति शब्दस्य ग्रहणं करणीयं स्यात्। अत्र विकृततया कौसल्य इति कर्मार्य इति अनयोः विकृतयोः ग्रहणं किमर्थं कृतं वर्तते इति प्रश्नः। भाष्यकारः कथयति एवं विकृताभ्यां यथा स्यात्, अर्थात् एवं विकृताभ्याम् एव तत्र प्रत्ययस्य उत्पत्ति स्यात्, अन्यस्य न स्यात्। उच्यते अत्यल्पम् इदम् उच्यते कौशल्यकर्मार्याभ्यां च, किन्तु कौशल्यकर्म इति तत्र अल्पं वर्तते। इतः अपेक्षया अपरमपि एतस्य स्वरूपं वाक्यस्य भवतु नाम कीदृशं स्वरूपं स्यात् तदा उच्यते फी प्रकरणे दग् कौशलकर्मारच्छाग वृषाणां युट् च, अर्थात् फी प्रत्यय विधान प्रसंगे तत्र न केवल कौशल्यकर्मार्भ्यवे तत्र फी प्रत्ययः भवति, अपि दौ शब्दात् कौशल शब्दात् कर्मार शब्दात् छाग शब्दात् वृष शब्दात् एतेभ्यः शब्देभ्यः एव अत्र फीय प्रत्ययः भवति। अथ च फीयः युडागमश्च भवति, युड् इति आगमः भवति, टित्वात् आदौ जायते। तो फी प्रकरणे दौ कौशलकर्मारच्छाग वृषाणां युट् चेति वक्तव्यं। यथा दौ शब्दात् दागव्यानि, कौशल शब्दात् कौशल्यानि, कर्मार शब्दात् कार्मार्याणि, छाग शब्दात् छाग्यानि, वृष शब्दात् वार्ष्याणि एतानि रूपाणि सिद्ध्यन्ते। अत्र प्रश्नः भवति, अयं यः युट् आगमः क्रियते तर्हि अत्र यदागमः तद्गुणीभूतः तद्ग्रहणेन गृह्यन्ते इति रीत्या अयं युडागमः फीति प्रत्ययस्य तत्र अङ्गं स्यात्। फलतः अत्र किं भवेत्, अत्र यतोहि अत्र फाढाखाचागां प्रत्यादीनाम् इत्यादि सूत्रेण प्रत्ययादिभूतः यः पकारः तस्य स्थाने अत्र आयन् इति आदेशः भवति, किन्तु अत्र यदा यकारः भवति चेत् तर्हि अत्र प इति प्रत्ययादिः न स्यात्, तस्य स्थाने आयन् इति आदेशः कथं भवितुम् अर्हति इति प्रश्नः। अतएव अत्र उच्यते भगवता भाष्यकारेण यदि युट् क्रियते युट् कृतयानित्वात् आदेशः न प्राप्नोति। भाष्यकारः अत्र विकल्पं स्थापयति, इदं हि सम्प्रदार्यम् आदेशः क्रियतां युट् इति किमत्र कर्तव्यम्, अर्थात् पूर्वम् अत्र युड आदेशः स्यात्, अनन्तरं तत्र युड् इति आगमः स्यात्, अनन्तरं तत्र आदेशः स्यात्, अथवा पूर्वम् आदेशः स्यात् पश्चात् युट् स्यात्, किमत्र करणीयम्। उभयोः प्राप्तिः एकेनैव सूत्रेण, किन्तु एककालावच्छेदेन उभयोः प्राप्तिः न भवितुमर्हेत् इति अत्र विषयचिन्ता काचन भगवता भाष्यकारेण मनसि वर्तते। तदादाय अयं तत्र विचारः प्रस्तुतः। भाष्यकार अत्र समादधाति परत्वात् आदेशः, अत्र परत्वात् पूर्वम् आदेशः भवति, अर्थात् आयनेन फडाखजगां प्रत्यादीनाम् इति सूत्रेण पूर्वं तत्र फ इत्यस्थाने आयन इति आदेशः, अनन्तरं तत्र युड् भवति, किन्तु स्थितिः किम्, परत्वात् नित्यं बलवत् इति एषा परिभाषा वर्तते। अत्र किं भवति, युड् नित्यः वर्तते, आदेशः अनित्यः। कथमिति चेत् युटि कृते आदेशः न प्राप्तः, किन्तु युडागमः कृते अग्रते प्राप्तः। कृताकृत प्रसंगी विधिर्नित्यः इति कश्चन नियमः वर्तते। अतः नित्यात्वात् पूर्वं युडागमः एव भवितुमर्हति। नित्यः युट् कृतेपि आदेशे प्राप्नोति अकृतेपि इति भाष्यग्रन्थः। भाष्यकारः कथयति न केवलम् अत्र आदेशः अनित्यः अपि तु युडपि अनित्यः वर्तते। कथमिति, अन्यस्य कृते प्राप्नोति अन्यस्य अकृते, अर्थात् यदा आदेशः भवति तदा आयन इति उद्दिश्य अत्र युडागमः विधीयते। आदेशः चेत् न भवति तर्हि फि इति उद्दिश्य अत्र युडागमः विधीयते। तो शब्दान्तरस्य प्राप्नुवान् विधिरनित्यः इति एषा परिभाषा वर्तते। अत्र पूर्वम् उद्देश्यं भवति आयन इति, पश्चात् उद्देश्यं भवति फि इति। एवं रीत्या
शब्दान्तरस्य प्राप्नुवन् विधि अनित्य इति नियमस्य सत्त्वात् अत्र यथा अत्र आदेशः अनित्यः तथैव युडागमोऽपि अनित्यः। तो उभयोः विध्योः अनित्यत्वात् परत्वात् अत्र आदेशः इति भाष्याशयः। अत्र अन्यस्य कृते आदेशः प्राप्नोति, अन्यस्य कृते शब्दान्तरस्य प्राप्नुविधिः नित्यो भवति। अनेन अतः अत्र युडागमात् पूर्वम् अपरत्वात् आदेशः, अनन्तरं युडागमः। एवं रीत्या अत्र कौशल्यायनिः कार्मार्यायनिः इति एतेषां प्रयोगाणां सिद्धिः भवितुमर्हति। तत्र भाष्यकारः पुनः शङ्कते अन्तरङ्गस्तरिः युट्, यतोहि परनित्यान्तराङ्गापवादानाम् उत्तरोत्तरं बलीयः। अत्र परनित्यत्वात् अन्तरङ्गं बलवान्, तो अन्तरङ्गत्वात् तत्र युट् भविष्यति। अत्र अन्तरङ्गता का, कथम अन्तरङ्गता भवति, यतोहि अन्तर्भूतनिमित्तकत्वम् अन्तरङ्गत्वम्। अत्र अन्तरङ्गता कथं सिद्ध्यति? भाष्यकारः कथयति उत्पत्तिसंयोगेन युडुच्यते, अर्थात प्रत्यय विधान संयोग शिष्टः युडागमः, तस्मिन् एष उत्पत्ति संयोगेन युडुच्यते। किन्तु आदेशः कदा उत्पन्ने प्रत्यये प्रकृति प्रत्ययौ आश्रित्य अंगस्य आदेशः उच्यते। उत्पन्न प्रत्यये उत्पन्ने प्रकृति प्रत्ययौ आश्रित्य इयं प्रकृतिः अयं प्रत्ययः इति ज्ञात्वा पुनः यः प्रत्ययः फि इति प्रत्ययः तस्य यः आदौ फकारः तस्य स्थाने आदेशः आयन इति भवति। एवं रीत्या अत्र बहिर्भूतनिमित्तकत्वं वर्तते कस्य, आदेशस्य। अन्तर्भूतनिमित्तकत्वं कस्य वर्तते, युडागमस्य। अतः अन्तरङ्गः युट्, बहिरङ्गः अत्र आदेशः। आदेशात् प्रागेव अत्र युडागमः भविष्यति। एवं रूपेण कश्चन प्रश्नः पुनः उपस्थापितः भगवता भाष्यकारेण, उत्तरमपि स एव ददाति। आदेशोऽपि अन्तरङ्गः, न केवलं युडदन्तरङ्गः, अपि तु आदेशोऽपि अन्तरङ्गः वर्तते। कथमिति चेत् उच्यते, वक्ष्यत्येत आयनादिषूपदेशिवद्वचनं स्वरसिद्ध्यर्थम्। अर्थात अत्र आयनेन या फडाखाजगां प्रत्ययादीनाम् एतेषां तत्र आदेशानां विधानं कथं वर्तते, तत्र उपदेशिवद्वचनं वर्तते स्वरसिद्ध्यर्थम्। अर्थात यदा फि इति प्रत्ययः तदानीमेव प्रत्ययस्यादेः फकारस्य आयनादेशात् सद्य एव भवति। अस्माद्धेतोः अत्र तस्य आयनादेशस्य तत्र उपदेशकालेव सत्त्वात्, उपदेशावस्थायामेव यत् उपदेशकाले तु न भवितुमर्हति, पूर्वं तु एतस्य आयनादेशः, किन्तु अत्र एवम् उच्यते उपदेशिवत् स्वरूपं तस्य वर्तते। अतः तत्र उपदेशिवत् स्वरूपं, अतः एव वद्ग्रहणं कर्तव्यम्। उपदेशिवत् वचनम्, उपदेशिना तुल्यम् उपदेशिवत्। एवं रूपेण अत्र एतस्यापि अन्तरङ्गता सिद्ध्यति। तथा अतः उभयोः अन्तरङ्गयोः सत्त्वात् पुनः कस्य विधानं भवितुमर्हति, तदा उच्यते अनवकाशस्तर्हि। अनवकाशः विधि अपवादः, अन्तरङ्गात् अपवादः बलवान् भवति इति कृत्वा अत्र अवादत्वात् युट् करणीयः इति कश्चन पक्षः उपस्थापितः। एवं तर्हि तत्र युडागमः भविष्यति। यदा युडागमः भविष्यति तर्हि आयन इत्यादेशः भवितुमर्हति। अतः अत्र अयं दोषः इति एवम् उच्यते। तत्रोच्यते भवतूनां तर्हि तु कौशल्यायनिः कार्मार्यायनिः इति इत्यादि प्रयोगाणां सिद्धिः न भवितुमर्हति। तर्हि किं करणीयम्? भाष्यकारः विचार कहते एवं करोतु, अत्र युड आगमः न करोतु, युक् आगमः करोतु, युक् इति आगमः भवतु। एवं तर्हि पूर्वान्तः करिष्यते। पूर्वान्तः करिष्यते चेत् तर्हि न कश्चन दोषः। तत्र कौशल्यायनिः कार्मार्यायनिः छाग्यायनिः वार्ष्याणि एतेषां समेषां प्रयोगाणां सिद्धिः स्यात्। भाष्यकारः कथयति अत्रापि दोषः। यदि पूर्वान्तः क्रियते दागव्यायनिः इति न सिद्धेत्, यतोहि दगु शब्दात् यदा फि इति प्रत्ययः भवति, दगोः अपत्यं पुमान् दागव्यायिनिः, तत्र दगु
फी इत्यवस्थायाम् अत्र फ इति आयनादेशे कृते युडागमे सति अत्र दगु य आयन इत्यवस्थायाम् और गुणः इति सूत्रेण गुणे आदि वृद्धाधिकार्ये सति अवादेशे च सति दागव्यानिक रूपं सिद्ध्यति। यदि अत्र यु इति युडागमः अत्र युगागमः स्यात् तर्हि अत्र पूर्वान्तः स्यात्। फलतः अत्र यकारादि प्रत्ययाभावात् तत्र गुणादिकार्यं न स्यात्, अवादेशः न स्यात्, दागव्यानि इति रूपं न भवितुम् अर्हेत्। अतएव अत्र कथे और गुणः इति न प्राप्नोति। तर्हि किं करणीयम्? भाष्यकारः भवति भवतु नाम तर्हि अत्र तु दोषः भवति, प्रयोगसिद्धिः न भवितुम् अर्हेत्। अस्तु तर्हि परादिरेव करणीयः। तत्र पुनः अपि सः दोषः स्मारितः भगवता भाष्यकृतेन चोक्तं युटि कृते अनादित्वात् आदेशो न प्राप्नोति। उच्यते नैष दोषः सिद्धं तु आदिष्टस्य युट् वचनात् सिद्धमेतत्। कथम्? आदिष्टस्य युट् वचनात् अर्थात् अत्र युडागमः भवति। आदिष्टस्य न पूर्वम् आदेशः भवति, अनन्तरं युडागमः। सिद्धं तु आदिष्टस्य अर्थात् आदेशयुक्तस्य आयन इत्यस्य अत्र युडागमः भवति। तेन न कश्चन दोषः सिद्धमेत। कथम्? आदिष्टस्य युडोविजनात् युड् चादिष्टस्य इति वक्तव्यम्। तत्र युड् आदिष्टस्य वक्तव्यम् इति तर्हि आदिष्टस्य इति तत्र करणीयं स्यात्। फीमे प्रकरणे दगु कोसल करमाराच्छागभृषाणाम् आदिष्टस्य युट् च एवं रूपेण वाक्यं स्यात्। तर्हि उच्यते एवं नहीं, एवं न वक्तव्यं। तत्तर्हि वक्तव्यं न वक्तव्यं। कथं? चेन संनियोगः करिष्यते युट् च। तो चेन संयोगः करिष्यते इत्युक्ते इत्यस्य किं तात्पर्यम्? अर्थात् तत्र पूर्वं फीय प्रत्ययः फी इत्यस्य फकारस्थाने आयन इति आदेशः, तस्य तदनन्तरम् अत्र युडागमश्च। तो अत्र चेन संयोगः करिष्यते युट् च किंच यच्चन्यत् प्राप्नोति। अर्थात यत् यत् तस्मिन् स्थले प्राप्नोति तत् तत् सर्वं भवति। प्रश्नः भवति किंचान्यत् प्राप्नोति? आदेशः प्राप्नोति। तो आदेशः प्राप्नोति, युडागमश्च प्राप्नोति। पूर्वम् आदेशः, पश्चात् युडागमः, अनन्तरम् अन्यत् कार्यम्। एवं रीत्या एतेषां समेषां प्रयोगाणां सिद्धिः भवितुमर्हति, न कश्चन दोषः। इत्थं भगवान् भाष्यकारः एतस्य सूत्रस्य व्याख्यानं कृतवान्। अग्रे तावत् सूत्रं वर्तते वाकिनादीनां कुक्ष। वाकिनादीनां कुक्ष इति सूत्रविषये तत्र काशिकाकारः किं समाधाति, कथं समादधाति, कथं व्याख्याति एतत् सूत्रं वयं विचारयामः। वाकिन आदीनाम इति स्वरूपं वर्तते वाकिनादीनां कुक्ष। अर्थात् वाकिन इत्येवम् आदिभ्यः शब्देभ्यः अपत्ये अर्थे फीय प्रत्ययः भवति। तत् संनियोगेन, तस्येन अर्थात् फीय प्रत्यय संनियोगेन एषां कुगागमश्च, एषाम् अर्थात् वाकिन गण पठितानां शब्दानां कुगागमश्चापि भवति। अत्र कश्चन अन्यः विषयः प्रतिपाद्यते काशिकाकारेण, यत् इह वृद्धम् अगोत्रं शब्दरूपं तस्य आगमार्थमेव ग्रहणम्। यदि ये वृद्धं वर्तते किन्तु अगोत्रं, गोत्रविषये तत्र स्वरूपं नास्ति। यतोहि अत्र अपत्य इति पदेन अनन्तरापत्यं, गोत्रापत्यं, युवापत्यम् इति अपत्यत्रयं गृह्यते। अत्र अगोत्रम् इत्युक्ते अनन्तरापत्यम् इति ग्राह्यं। तो यदि ये वृद्धाम् अगोत्रम् अर्थात् अपत्य रूपं क्या, यतोहि अत्र अपत्याधिकारः वर्तते, अतएव शब्दे अपत्येर्थे एव फीय प्रत्ययः भवति। किन्तु अगोत्रम् अर्थात् गोत्र रूपम् अपत्यं न भवेत्। एवं शब्द रूपं तस्य आगमार्थं, यतोहि तत्र अपत्यार्थे तु अन्योपि प्रत्ययः स्यात् किन्तु आगमः न स्यात् इति कृत्वा अत्र आगम विधानार्थमेव एतस्य ग्रहणं वर्तते। अन्येषाम् उभयात्, अन्येषाम् अर्थात् गोत्रादीनां कृते तत्र उभयार्थं वर्तते।
तो वाकिन कायनिः इत्यत्र वाकिनस्य अपत्यं पुमान् इति विग्रहे अत्र पिङ् प्रत्ययः पुगागमश्चादि कार्यकृते सति अत्र वाकिन कायनिः गारेध कायनिः अत्र एतत् सूत्रं पिङ् विधायकम् इय प्रत्ययस्य अपवादः वर्तते। अतएव अत्र ग्रंथकारः कथयति इयाद्यपवादो योगः अर्थात इञ ण्य इत्यादि प्रत्ययान अपादत्वात् प्रवाद्य अत्र फिय प्रत्यय विधानार्थम कुगागम विधानार्थम एतत् सूत्रं वर्तते। उदीचाम इत्याधिकारात् पक्षे तेपि भवन्ति। उदीचाम इत्युक्ते उदीचाम मतेन, तेन उदीचाम मते भवति कार्यम्, पाणिनि मते न भवति। तेन पाणिनि मते तत्र तेपि प्रत्ययः भवन्ति इति कथनस्य आशा। उदीचाम इत्यधिकारात् पक्षे तेपि भवन्ति, यतोहि वैकल्पिकी प्रवृत्तिः भवति तत्र आचार्य विशेषस्य ग्रहणात्। तेन इय प्रत्यय कृते सति वाकिनिः इत्यपि भवति। गारेधिः इति तत्र गारेध शब्दात् भवति। अत्र वाकिनादि गणे के शब्दाः पठिताः इति जिज्ञासायां ग्रंथकारः वदति वाकिन गारेध कार्कट्य काक लंका इति एतानि पंचशब्दस्वरूपाणि कथितानि सन्ति। एकं तत्र गणसूत्रमपि वर्तते चर्मि वर्मिणोर्न लोपश्च, अर्थात चर्मन शब्दात् वर्मन शब्दात् अपि अत्र फिय प्रत्ययः भवति, किन्तु तत्र नकारस्य लोपः भवति। तेन चर्मकायिणी वर्मकायिणी इत्यादि रूपस्यापि सिद्ध भवति। तो एवं काशिका दृष्ट्या वाकिनादीनां कुक्ष इति सूत्रस्य व्याख्यानं भवति। भाष्यकारः अत्र विचारयति वाकिनादीनां कुक्ष। अत्र प्रश्नः भवति किं पुनः अयं कुट पराधिः क्रियते, अर्थात वाकिनादीनां कुक्च इति न भवतु, वाकिनादीनां कुट च इति भवति। कुट इत्युक्ते अत्र परादित्वं स्यात्, अर्थात प्रत्ययस्य आदि स्यात् टित्वात्। एवं करणीयं वा? तदा उच्यते कुटि प्रत्ययादेः आदेशानुपत्तिः अनादित्वात्। अत्र कुटि इति स्यात्, तत्र किं स्यात्? अत्र कुटि इति कृते प्रत्ययादि ककारः स्यात्, फकारः न स्यात्, तर्हि अत्र आदेशोपपत्तिः न भवितुमर्हेत्। अर्थात तत्र आयनेनिय इत्यादि सूत्रेण अत्र फकारस्य आयन इति आदेशः न स्यात्, तस्य ककारस्य तत्र तद्वयत्वेन तत्र ग्रहणात् यदाङ् इति न्यायेन। किं कारणम्? अनादित्वात्, कुटि कृते अनित्यत्वात् आदेशः न प्राप्नोति। एवं तर्हि पूर्वान्तः करिष्यतः। अतः अत्र कुक च इति क्रियते, कुट च इति न क्रियते। अति इति पूर्वान्तः करिष्यते। तत्र पूर्वान्ते न लोपवचनम्, यदि पूर्वान्तः क्रियते न लोपः वक्तव्यः। यथा अत्र चर्मन शब्दः वर्मन शब्दः चार्मिकायिणिः वार्मिकायिणिः इति भवति। अत्र एतेषां सिद्धिः कथं स्यात्? क्षम्यतां, चर्मिन शब्दः वर्मिन इति शब्दः वर्तते। तो चर्मिन इति शब्दः वर्मिन शब्दः अत्र न लोपो वक्तव्यः। तदा उच्यते न लोपः प्रातिपदिकन्तस्य इति सूत्रेण लोपः स्यात्। तदा उच्यते न लोपः प्रातिपदिकस्य न लोपः न प्राप्नोति। कथं न प्राप्नोति? परादौ तु पुनः सति न लोपः इति न लोपः प्राप्नोति। यतोहि अत्र न लोपः भवति प्रातिपदिकान्तस्य नस्य लोपः भवति। अत्र तु प्रातिपदिकान्ते अत्र ककारः भवति, नकारस्तु भवत्येव नहीं। तर्हि कथं नकारस्य लोपः स्यात्? अतः पृथक्तया न लोपवचनं करणीयं, पूर्वान्ते करणीयस्य। न लोपः प्रातिपदिकान्तस्य इति न लोपः न प्राप्नोति, परादौ तु पुनः सति न लोपः प्रातिपदिकान्तस्य न लोपः सिद्ध्यति। तदा उच्यते अस्तु तर्हि परादिरेव भवतु, अर्थात् कुट च इति करणीयं। तदा उच्यते कुटि कृते अनित्यत्वात् आदेशः न प्राप्नोति, अर्थात् उभयत्र दोषः। कुट च इति क्रियते तर्हि अत्र फकारस्य आयन आदेशे तत्र दोषः। परादित्व पूर्वान्तत्व अर्थात कुक च इति क्रियते तर्हि चार्मिकायिणिः वार्मिकायिणी यत्र नकारस्य लोपस्य विषये तत्र दोषः।
किं करणीयम्? भाष्यकारः कथयति अस्तु तर्हि परादिरेव करणीयम्। ननु चोक्तं कुटिकृते अनादित्वात् आदेशः न प्राप्नोति। तदा अत्रापि कौसल्यकरमार्याभ्यां च इति विषये यः तर्कः दत्तः स एव तर्कः अत्रापि उपस्थाप्यते। सिद्धं तु आदिष्टस्य कुटवचनात् सिद्धमेतत् कथं कुटवादिष्टस्य इति वक्तव्यं तत्तर्हि वक्तव्यं न वक्तव्यं चेन संयोगः करिष्ये कुट्च किंच यच्चान्यत् प्राप्नोति किंचान्यत् प्राप्नोति आदेशः सिद्ध्यति सूत्रं तर्हि विद्यते। अर्थात् एतद् वक्तव्यं वा न वक्तव्यं कथं न स्यात् चकार संयोगेनैव सर्वं स्यात् अर्थात् कुडागमोऽपि स्यात् अथ च तत्र फकारस्य आयनादेशोऽपि स्यात् एवं रीत्या सर्वं सिद्ध्यति। किन्तु किं स्यात् तत्र कुट्च इति यदा क्रियते भवता तर्हि अत्र सूत्रभेदप्रसङ्गः। यतो हि सूत्रकारः वाकिनादीनां कुक्च इति सूत्रकारः वदति कुट्च इति कृते सूत्रभेदः स्यात् सूत्रं तर्हि भिद्यते इति भाष्यकारः कथयति। तर्हि अत्र किं समाधानं करोमि? भाष्यकारः एव समाधाति यथा न्यासम् एव अस्तु अर्थात् वाकिनादीनां कुक्च इति सूत्रस्य यत् स्वरूपं वर्तते तदेव स्वरूपमेतस्य सूत्रस्य भवतु। ननु चोक्तं पूर्वान्ते नलो वचनमिति नलो वचनस्य तत्र दोषः स्यात् नलोपः कथं भवितुमर्हेत्? नलोपः प्रातिपदिकसूत्रस्य प्राप्तिरेव तत्र नास्ति उच्यते नैष दोषः क्रियते एतन्न्यास एव चर्म वर्मिणो नलोपश्च अर्थात् अत्र पृथक्तयाकरणस्य चर्मिन् शब्दात् वर्मिन् शब्दात् तत्र प्ञ प्रत्ययः भवति तेनैव नकारस्य लोपोऽपि भवति। एवं भूतः न्यासः एव अर्थात् गणपाठे एव एतद् गणसूत्रं क्रियते तेनैव सर्वं सिद्ध्यति पृथक्तया पाणिनिसूत्रे किमपि परिवर्तनं न करणीयम् इति तात्पर्यं वर्तते एतस्य शास्त्रस्य। अग्रे तावत् विचारः भवति कारिभ्य इयः अगोत्रात् फिय प्रतिषेधेन। अत्र यतो हि एतस्य विषये तत्र चिन्तनं वर्तते। किं चिन्तनमस्ति यत् अत्र कार्यशब्दाः एव सन्ति। कार्यशब्दाः नाम तत्र ये शब्दाः तत्र कार्यवाचकाः नाम तत्र शिल्पकार्यवाचिनः सन्ति। तत्र विषये अत्र करणीयं कार्यं वर्तते तस्य सिद्धि कथं स्यात् तद्विषये अत्र विचारः भवति। कारिभ्य इय भवति इति इत्येतस्मात् अगोत्रात् फिय भवति प्रतिषेधेन। कारिभ्य इय भवति एतस्मात् अगोत्रात् फिय प्रत्ययः भवति विप्रतिषेधेन फिय प्रत्ययः भवति। तत्र विप्रतिषेधस्य तात्पर्यं किं भवति? अन्यत्या अन्यत्र लब्धावकाशयोः एकस्मिन् युगपत् प्रवृत्तिः विप्रतिषेधः। तत्र कस्य कुत्रावकाशः इति विषये उच्यते। कारिभ्यो इय भवति इत्यस्य अवकाशः अयस्कारिः लघुकारिः इत्यत्र। अत इ इति सूत्रेण अयस्कार शब्दात् लौहकार शब्दात् तत्र इ प्रत्यय कृते सति अयस्कारिः लौहकारिः इति सिद्ध्यति। फियः तत्र वर्तते अवकाशः अत्र तपःशब्दात् सम्मितिक शब्दात् अत्र आयन फिय प्रत्यय कृते सति तापसायनिः साम्मितिकायनिः इति प्रयोगयोः सिद्धिर्भवति। अत्र नापितायनिः अत्र उभयोः प्राप्तिः वर्तते। नापित शब्दात् नापितस्य अपत्यम् इति विग्रहे अत्र तत्र इ प्रत्ययस्य प्राप्तिः वर्तते। अत इ इति सूत्रेण एवं अत्र फिय प्रत्ययस्य प्राप्तिः वर्तते। अत्र फिय प्रत्ययः भवति विप्रतिषेधेन तेन नापितायनिः इति भवति नापितिः इति प्रयोगः न भवति। एवं रूपेण अत्र भाष्यकारः अत्र विचारं कृतवान्। अग्रे तावत् सूत्रं वर्तते
मनोर्जाता वै यतौ शुक् च इति सूत्रं वर्तते। एतस्य विषये तत्र काशिकाकारः वदति, अर्थात अत्र मनुशब्दात् अय यत् इत्येतौ प्रत्ययौ भवतः। तत्संयोगेन शुगागमः समुदायेन चेत् जातिः गम्यते। अत्र मनोः अपत्यं मानवः मनुष्यः इति प्रयोगद्वयस्य सिद्धिर्भवति। मानुषः इति प्रयोगस्य अपि सिद्धिर्भवति। तो मनोर अपत्यम इति विग्रहे अण प्रत्यय कृते सति मानवः इति रूपं जायते। किंतु मनोर्जाता वै यतो शुक्च इति सूत्रेण यदा मनुशब्दात् अपत्यर्थे अय प्रत्ययस्य विधानं भवति तदा मन और शुगागमश्च भवति संयोगशिष्टः शुगागमः। तेन अत्र मानुषः इति रूपं सिद्ध्यति। अर्थात मनुष श अ आदिवृद्धौ सत्यां मानुष इति रूपं जायते मानुषः इति। एवं यथ प्रत्ययः क्रियते तर्हि अत्र मनुषुक या वर्णसम्मेलने अनुबन्धादि लोपे कार्ये कृते सति मनुष्यः इति रूपं भवति। एतो प्रत्ययो भवतः तत्संयोगेन शुगागमः। किन्तु अत्र मनुष्य इति शब्दात् मानुषशब्दात् सामान्य रूपेण प्रयोग विषयेन भवति। कश्चिन् नाम कस्यचित् मानुषः मनुष्यः तर्हि प्रयोगः न स्यात्। किन्तु समुदायेन चेत् जातिर्गम्यते। प्रकृति प्रत्यय समुदायेन यदा जातिः गम्यते तदैव अत्र प्रयोगः मानुषः अर्थात् मनुष्यत्व जात्यवच्छिन्नः एवं रूपेण तत्र भवति। अतः अयं मनुष्यः अयं मानुषः इति रूपेण जाति विषये एव अर्थात् जातु शब्दौ जाति शब्दौ एतौ जाति शब्दौ नाम जातिवाचकौ शब्दौ एतौ भवतः इति कथनं वर्तते काशिकाकारस्य। अपत्यार्थः अत्र नास्त्येव तथा च मानुषा इति बहुषु न लुक् भवति। अर्थात अपत्यार्थः अत्र प्रत्ययः अयं नास्ति। तर्हि मनोर्जाता जात्यर्थे एवं तत्र कथं मनोर्जातः मानुषः मनुष्यः एवं रूपेण अत्र तत्र तत्र जातः इति सूत्रेण अत्र कार्यं करणीयं मन्ये। अपत्यार्थः अत्र नास्ति इति तत्र निषेधं विदधाति काशिकाकारः। तथा च अतएव बहुत्व विवक्षायाम् अत्र प्रत्ययस्य लुक् न भवति। अन्यथा ययोश्च इति सूत्रेण अत्र लुक् स्यात्। तेन मनुः इत्येव रूपं स्यात्, मानुषः इति रूपं न स्यात्, तो मनवः इति स्यात्। तेन मानुषः मानुषौ मनुष्यः मनुष्यौ मनवः बहुत विवक्षाम एवं रूप में स्यात् चेत् अपत्यार्थे कृते या योश्च इति सूत्रेण अत्र लुक् स्यात्। अत्र तु न भवति। अतएव अपत्यवीक्षायां तु अणैव भवितव्यम्। अपत्यवीक्षा अत्र मानवी प्रजा अत्र यथा पूर्वम् अस्माभिः उक्तं स्यात् आसीत् यत् अपत्यार्थे अत्र अण् प्रत्ययः भवति तेन मानवी प्रजा जातः। अपत्ये कुत्सिते मूढे मनोरौत्सरिकः स्मृतः नकारस्य च मूर्धन्यः तेन सिद्ध्यति मानवः। अर्थात अपत्यार्थ विषये कुत्सिते अर्थे मूढे अर्थे अत्र मनु शब्दात् औत्सर्गिकः अण् प्रत्ययः। अत्र तत्र नकारस्य च मूर्धन्यः एवमेव तत्र बालक विषये तत्र मनु शब्दादेव तत्र नकारस्य अणत्वं भवति। नकारस्य मूर्धन्यस्तेन सिद्ध्यति मानवः। मानवः मानवः इत्यत्र नकारस्य अणत्वे सति मानवः इत्येतत् मानवेव मानवकः एवं रूपेण अत्र सिद्धेः विचारः अत्र कृतः वर्तते। अत्र हरदत्तः अत्र प्रश्नं कृतवान्। अत्र न दण्डपाणि माणवान्ते वादिषु इति अत्र नत्वसिद्धिर्भवतु
तदा उच्यते अर्थविशेषस्य अनिश्चयात्। अर्थविशेषस्य अनिश्चयात् अत्र न भवति। अनधीतवेदत्वान् मूढत्वम्। अत्र मूढविषये मानवः इति रूपं भवति। यः मूढः वर्तते, मूढविषये। अतएव अनधीतवेदत्वात् मूढत्वं विहिताकरणात् प्रतिषेधसेवनाच्च कुत्सितत्वम्। मूढत्वं नाम अनधीतवेदत्वं, कुत्सितत्वं नाम विहिताकरण प्रसिद्ध सेवनत्वं कुत्सितत्वम्। एवं रूपेण कुत्सितः कः यः विहितस्य विहित कार्यं वेद विहितं कार्यं न विदधाति, वेद प्रतिषिद्धं कार्यं विदधाति, सः कुत्सितः भवति। यश्च वेदादीन् नाधीते सः मूढः भवति। एवं रूपेण अनयोः शब्दयोः परिभाषणं कृतवान् हरदत्तः। इत्थम् अत्र काशिका ग्रन्थे एतस्य सूत्रस्य विवेचनं वर्तते। भाष्ये तावद् वयं विचारयामः। भाष्ये कीदृशः विचारः अत्र तदेव श्लोकवार्तिकमत्र उच्चरितं वर्तते। पत्ते कुत्से गूढे मनोरोसद्विकाः स्मृता नकारस्य मूर्धन्यस्तेन सिद्ध्यति मानवः। अत्र एतस्य व्याख्यानं कैयटः विदधाति। अत्र एतस्मिन् अर्थे कुत्से अर्थे अपत्ये अर्थे मूढे अर्थे मनुशब्दात् तत्र औत्सर्गिक अर्थात् अण् प्रत्ययः सिद्धः भवति। अत्र न दण्डमाणवान्ते वा शिशु इति निपातात् अणो सिद्धः न भवति। तत्र निपातनात् विशेषस्य निश्चयस्य अभावात् अनधीतविद्यत्वात् मूढत्वं विहिताकरणात् निषिद्धाचरणात् च कुत्सितत्वम् इत्येव कैयटग्रन्थः। यः कैयटग्रन्थः स एव हरदत्तेन गृहीतः वर्तते। एवम् अनेन जायते। यदि शुकपूर्वान्तः क्रियते मानुषाः बहुषु लोपः प्राप्नोति। यदि शुकपूर्वान्तः क्रियते तर्हि मानुष इत्यत्र बहुत्वेक्षायां लोपः प्राप्नोति। मानुषाणां संघः संघाङ्कलक्षणे संघाङ्कलक्षणेष्वययञ्यामण् इति अण् प्राप्नोति। अतः अत्र पूर्वान्ते अर्थात् शुक इति आगमे कृते दोषः बहुत्वविवक्षायाम् अस्तु तर्हि पराधिः करिष्यते। पराधिः क्रियते मानुषी अयन्तत्वात् इतिकारः न प्राप्नोति। अर्थात मानुषी इत्यत्र सारङ्गवाद्यो ङीन् इत्यनेन ङीन् प्रत्ययः न स्यात् चेत् पराधिः क्रियेत इति दोषः। अतएव उच्यते अस्तु तर्हि पूर्वान्तः करिष्यते। पूर्वान्तः एव कृतः शुक इत्येव कृते शुट् इति न क्रियते। तर्हि मानुषाः कथं स्यात्। मानुषाणां संघः मानुषाः उच्यते उभयत्र लौकिकस्य गोत्रस्य ग्रहणम्। अत्र लौकिकस्य गोत्रस्य ग्रहणं क्रियते। अत्र शास्त्रीयं गोत्रं न क्रियते। शास्त्रीयं गोत्रं किमस्ति। शास्त्रीयं गोत्र अपत्यं पौत्र प्रभृति गोत्रम् इति शास्त्रीयं गोत्रं वर्तते। लौकिकं गोत्रं किमस्ति। ऋषिवंशप्रभवत्वं तत्र गोत्रत्वेन गृहीतं वर्तते। तेन रूपेण तत्र लौकिकं गोत्रम् अत्र लौकिकस्य गोत्रस्य ग्रहणं वर्तते। अत्र एतत् अत्र लौकिकं गोत्रं नास्ति इति कृत्वा अत्र न दोषः। किं तर्हि जातिः वर्तते। अत्र तु जातिः गृह्यते। तो जातेः ग्रहणात् न कश्चन दोषः। तो इह तर्हि मानुष्यकम् इति मानुष्यकम् इत्यत्र मनुष्य तत्र अत्र दोषः स्यात्। हलस्तद्धितस्य लोपः प्राप्नोति। तदा उच्यते पूर्वान्ते एव अयं दोषः नास्ति। परादौ अपि एष दोषः वर्तते। हलस्तद्धितस्य अत्र यकारस्य लोपः प्राप्नुयात्। यद्धि तद् हलः तद्धितस्य हलग्रहणं न तदंग विशेषणं शक्यं विज्ञातुम्। यद्धि तद् हलः तद्धितस्य इति हलग्रहणं न तदंग विशेषणं शक्यं विज्ञातुम्। अत्र एवं अत्र विचारः भवति। अत्र अपत्ये व्युत्पादितस्यापि मानुषशब्दस्य ब्राह्मणशब्दस्य इव जातिवाचित्वात्
अपत्यवाचित्वाभावः तथैव अत्रापि अपि तत्र अभावः एवं रूपेण तत्र यथा विज्ञातः वर्तते तत्र हलः सद्धितस्य इति हलग्रहणं न तदंग विशेषणं शक्यं विज्ञातुं तर्हि किं स्यात् उच्यते इह दोषः स्यात्। अत्र यतोहि तत्र हलस्तद्धितस्य इत्यत्र हलन्तात् अंगात् परस्तद्धितत् यकारस्य लोपः इति यदा एतस्य स्वरूपं तदा दोषः। हलस्तद्धि इति वर्तमाने आपत्यस्तद्धितेनात् इत्यनेन अत्र लोपस्य प्राप्तिः हलस्तद्धित इत्यत्र तु इ इति वर्तते अतः दोषः न स्यात्। तदा उच्यते इह हि दोषः स्यात् ब्रकाट्टेट्यण वार्केणीति अत्र दोषः स्यात्। अतः बृक् शब्दात् आयुधजीविसंगवचनात् स्वार्थे टेट्यण प्रत्यय कृते सति अत्र वार्केणी इति भवति अत्र दोषः स्यात्। तस्मात् उभाभ्याम् एव तत् वक्तव्यं प्रकृत्या अके राजन्य मनुष्य युवानः। अर्थात अत्र अके अर्थात अक विषये राजन्य शब्दः मनुष्य शब्दः युव शब्दः अत्र तत्र प्रकृति भावः भवति। प्रकृतेः सत्त्वात् तत्र अकारस्य लोपः न भवति। एवं रूपेण मनोर्जाता वै यतौ शुक् च इति सूत्रस्य व्याख्यानं भगवता भाष्यकारेण विहितम्। अग्रे तावत् सूत्रं वर्तते अपत्यं पौत्र प्रभृति गोत्रम। यस्य विषये पूर्वं चर्चा आसीत्। एतत् सूत्रं गोत्र संज्ञा बोधकं सूत्रं वर्तते। एतस्य विषये पूर्वं काशिका दृष्ट्या विचारः भवति अनन्तरं भाष्यदृष्ट्या विचारः विधास्यामः। अत्र काशिकाकारः वदति पौत्र प्रभृति यत् अपत्यं तद् गोत्र संज्ञं भवति। अत्र लोके तावत् अपत्य मात्रस्य लोके गोत्रत्वेन ग्रहणं भवति। अत्र गोत्र शब्दः अपत्य विशेषे प्रयुज्यते। अस्माद् हेतोः अत्र अपत्य मात्रस्य लोके गोत्रत्वात् अपत्य विशेष गोत्र शब्दस्य कथनात् अत्र कश्चन नियमः भवति। तो अत्र इयं परिभाषा अनियमे नियमकारिणी परिभाषा अनया रीत्या एतत् सूत्रं परिभाषा सूत्रं भवतु न संज्ञा सूत्रम् इति कदाचित् इयम् आशंका भवितुमर्हति। तदा उच्यते परिभाषा का भवति पूर्वं तत्र ज्ञातव्यं वर्तते। तत्र परिभाषायाः किञ्चित् लिङ्गं भवति। यल्लिङ्गम् आश्रित्य सा परिभाषा तत्र विद्यादिसूत्रेषु प्रवर्तते। यदा इगो गुणवृद्धि इत्यत्र गुणवृद्धि शब्दाभ्यां यत्र गुणवृद्धि विधीयते तत्र एषा परिभाषा इगो गुणवृद्धि परिभाषा प्रवर्तते। अत्र तत्र लिङ्गं तथा भूतं नास्ति येन एतस्य परिभाषया स्वरूपं भवेत्। एवमेव विप्रतिषेधे परं कार्यं विप्रतिषेधः तत्र लिङ्गं भवति। एवमेव सर्वत्र तथा स्वरूपं भवति। अपत्यं पौत्र प्रभृति गोत्रम इत्यस्य तादृशं स्वरूपं तादृशं किमपि लिङ्गं नास्ति। अतः एषा तत्र एतत् सूत्रं संज्ञासूत्रमेव वर्तते न तु परिभाषासूत्रम् इति अत्र अयं विचारः अत्र प्रवर्तितः वर्तते। सम्बन्धशब्दात् अपत्य शब्दस्य यद अपत्यं तदपेक्षया पौत्र प्रभृतेः गोत्र संज्ञा विधीयते। गर्गस्य अपत्यं पौत्र प्रभृति गार्ग्यः। तो पौत्र प्रभृति इत्युक्ते तत्र पुत्रस्य यः पुत्रः स तत्र गोत्रापत्यं कथ्यते। तो संबंधि शब्दात् अपत्य शब्दस्य यत् अपत्यं तदपेक्षा पौत्र प्रभृतेः यत्र गोत्र संज्ञा विधीयते। गर्गस्य अपत्यं पौत्र प्रभृति गार्ग्यः। एवमेव वत्सस्य अपत्यं पौत्र प्रभृति वात्स्यः। अत्र गर्गादिभ्यो इति सूत्रेण ये प्रत्येकते सति गार्ग्यः इति वात्स्यः इति अत्र प्रवर्तते। अपत्यमिपि विविदेशः अयं पौत्र प्रभृतेः। अपत्यमिति विविदेशः यत्र सामान्यतया भवन्ति किन्तु अयम् अपत्यमिति विविदेशः पौत्र प्रभृतेः वर्तते। अतः
अत्र गर्गस्य अपत्यं पौत्र प्रभृति एवं रूपेण कल्पना करणीया भवति। पौत्र प्रभृति इति कथं वर्तते? तो अन्यस्य मा भूत्, अर्थात यः तत्र अनन्तरापत्यं वर्तते तस्य न भवति इति कृत्वा अत्र पौत्र प्रभृति शब्दस्य ग्रहणं वर्तते। तेन कुञ्जस्य अनन्तरापत्यं कौञ्जिः, गर्गस्य अनन्तरापत्यं गार्गिः। अत्र गर्गादिभ्यो इति येन भवति, अपितु अत इञ सूत्रेण अत्र इञ प्रत्ययः तेन कौञ्जिः गार्गिः इति भवति। गोत्रप्रदेशाः एको गोत्रे इत्येवमादयः, अर्थात गोत्र इति शब्दस्य यस्य इति गोत्र इति संज्ञाया क्रियते तस्य क्वचित् प्रयोगः अपि स्यात्। यथा अत्र अदेङ्गुणः इति गुणशब्दः तेन आद्गुणः इत्यादिषु तत्र इको गुणवृद्धिः इत्यत्र अन्यत्र वा गुणशब्देन यत्र यत्र प्रयोगः तत्र तस्य तत्स्वरूपं भवति, तानि सूत्राणि तस्य प्रदेशत्वेन गृह्यन्ते। एवमेव पौत्रं प्रभृति गोत्रम् इति सूत्रेण या गोत्रसंज्ञा क्रियते तस्याः संज्ञायाः तत्र व्यवहारप्रदेशाः के सन्ति। अत्र उच्यते एको गोत्र इत्येवमादयः अनेकानि सूत्राणि सन्ति यत् गोत्रशब्दस्य प्रयोगः वर्तते। तो एवं रीत्या एतस्य सूत्रस्य व्याख्यानम् अत्र काशिकाग्रन्थे सञ्जातम्। अधुना वयं भाष्यदृष्ट्या विचारं कुर्मः। भाष्यकारः वदति तत्र पौत्रप्रभृतेर्गोत्रसंज्ञायां यस्य अपत्यं तस्य पौत्रप्रभृतिसंज्ञाकरणम् इति वार्तिकं वर्तते। पौत्रप्रभृतेः गोत्रसंज्ञायां पौत्रप्रभृतेः यस्य अपत्यं, गोत्रसंज्ञायाम् अर्थात् गोत्रसंज्ञा प्रसंगे पौत्रप्रभृतेः यस्य अपत्यं तस्य प्रभृतेः अत्र गोत्र इति संज्ञाकरणं भवति। पौत्रप्रभृति गोत्रसंज्ञायां यस्य अपत्य विवक्षा वर्तते तस्य पौत्रप्रभृते गोत्रसंज्ञा भवति इति वक्तव्यम्। एवं रूपेण वार्तिकार्थः भगवता भाष्यकारेण कथितः। गर्गोऽपि हि कञ्चित् प्रतिपौत्रः, गर्गोऽपि गर्गमुनिः अपि कञ्चित् प्रति अर्थात् स्व पितामहं प्रति सः पौत्रः भवति। गर्गोऽपि हि कञ्चित् प्रति पौत्रः, कञ्चित् प्रति इत्युक्ते स्वपितामहं प्रति पौत्रः भवति। तेन गर्गः अपि तत्र गार्ग्यः भवति। तत्र एवं रूपेण कुशिकोऽपि एवं कुशिक इति शब्दः, यदि गर्ग शब्दः कुशिक शब्दः एते सर्वे तत्र गोत्रवाचिनः शब्दाः वर्तन्ते लौकिकप्रयोग, किन्तु एतेपि तत्र कस्यचित् पौत्रः भवितुमर्हन्ति। तस्माद्धेतोः तत्रापि स्यात्। तो गर्गोऽपि हि कञ्चित् प्रति पौत्रः कुशिकोऽपि तत्र न भवतु, किन्तु तत्र न भवति। कथमिति चेत् यतोहि सः लौकिकगोत्रः वर्तते। अत्र लौकिकः गोत्रः नैव गृह्यते, पारिभाषिकः गोत्रः अर्थात् अतएव तस्य संज्ञा भवति। एवं रूपेण अत्र विचारः कृतः वर्तते। अत्र कश्चन विचारः अतीव शोभनतया प्रदीपकारेण विहितः वर्तते। अस्माभिः सः ज्ञातव्यः। तत्र पूर्वं तत्र जिज्ञासा भवति, ननु अपत्यमात्रस्य लोके गोत्रत्वात् अपत्यविशेषगोत्र शब्दस्य नियमात् परिभाषा इयं न्याय न तु संज्ञा। अयं विचारः तत्र पूर्वं हरदत्तेन उत्थापितः। उच्यते नैष दोषः लिंगवती परिभाषा भवति विध्यन्तरशेषभूता वा। तत्र परिभाषा स्वरूपं द्विविधं, लिंगवती विध्यन्तरशेषभूता न चेयं तथा च वृद्ध्यादयः सर्वार्थ प्रत्यायन योग्यापि संज्ञि विशेषे शक्यवच्छेद कारण संज्ञा उच्यन्ते। यथा च वृद्ध्यादयः वृद्धि प्रभृतयः शब्दाः सर्वार्थ प्रत्यायन योग्यः अर्थात् सर्वत्र सर्वार्थ प्रत्यायन योग्यः वर्तन्ते। तथापि तत्र संज्ञि विशेषे शक्यवच्छेद कारणात् तत्र ते संज्ञाः कथ्यन्ते। तथा इयमपि इति काश्यकारः एतस्य व्याख्यानं करोति। हरिकारिकामपि उपस्थाप्यते। व्यवहाराय नियमः संज्ञानां संज्ञिनि क्वचित्
संज्ञेन क्वचित् संज्ञानां व्यवहाराय नियमः भवति। यतो हि नित्य एव तु संबंधः डित्थादिषु गवादिवत् यथा गो इत्यादि शब्दानां तत्र पिंड विशेषे गो इति संज्ञा भवति एवं मिथ्या शब्दानामपि संबंधः तादृशः पिंड विशेषे वर्तते। एवमेव वृद्ध्यादीनां शास्त्रे अनेन शब्देन अयमर्थः बोधव्यः इत्याकारिका शक्य तत्र शक्त्यवच्छेद लक्षणा बुद्धि तत्र भवति। एवं रूपेण तेन वृद्ध्यादि शब्दानां तेन शब्देन तस्यैव अर्थस्य बोधकः भवति। किन्तु एषा या संज्ञा वर्तते यः सम्बन्धः वर्तते तसः तत्र नित्यः भवति। अकृत्रिमो हि सम्बन्धः विशेषण विशेषवत् अकृत्रिमा न तु कृत्रिमा सम्बन्धः भवति। एवं रूपेण हरिकारिकापि अत्र दत्ता वर्तते। अत्र गर्गोपीति गर्गोपि हि कञ्चित् प्रतिपौत्रः इति भाष्यग्रन्थमादाय अत्र प्रदीपकारः भवति। वदति वस्तुस्थित्या तस्यापि पौत्रत्वम् अवश्यं भावि। सत्यां च गोत्र संज्ञायां गोत्रादि यूनि वचनादि यूनि प्रत्यय प्रसंगः गर्ग्यादेव च यूनि इष्यते। गार्ग्यादेव अर्थात गोत्र यदा गर्गस्य अपत्य गर्गस्य गोत्रापत्यं गार्ग्या तदैव गार्ग्य इति शब्दात् युवापत्य अर्थे अत्र यञोषेति सूत्रेण अत्र फक् प्रत्यय कृते सति गार्ग्याण हि इति रूपं वर्तते। अतएव अत्र प्रत्यय गार्ग्यादेव च यूनि इष्यते एवं रूपेण अत्र व्याख्यानं काशिकाकारेण विहितम्। अत्र भाष्यकारः अग्रे कथयति यत् तत्र मा भूत् तर्हि वक्तव्यम् अर्थात् अत्र पौत्र प्रभृते गोत्र संज्ञां यस्यापत्य विपक्षात् तस्य पौत्र गोत्र संज्ञा भवति इति वक्तव्यम्। तर्हि तो वक्तव्यम् एतत् सर्वं वक्तव्यं वर्तते वा न वा उच्यते। न वक्तव्यं समर्थानां प्रथमाद् वा इत्यस्य अनुवृत्तिः समर्थानां प्रथमस्य यद् अपत्यं पौत्र प्रवृत्ति विज्ञायते अतः पृथक्तया तस्य ग्रहणस्य आवश्यकता नास्ति इति समर्थ ग्रहणादेव सर्वं सिद्ध्यति इति भाष्यकारः समादधाति। समर्थानां प्रथमा इति वर्तते। समर्थानां प्रथमस्य यत् अपत्यं पौत्र प्रवृत्ति इति विज्ञायते। एतस्य व्याख्यानं तत्र कैयटः विदधाति। यद्यपि अपत्य शब्दस्य संबंधी शब्दत्वेन चोद्यम एतत् परिह्रियते। न हि गर्ग शब्दस्य अपत्यत्वं गर्ग शब्दस्य अपत्यत्वं नास्ति सदपि वस्तुत्यर्थः तथापि परिहांतर शब्द सद्भावात् भाष्यकारेण एतन्नोक्तम्। भाष्यकारेण समर्थानाम् इत्यनेनैव तत्र तस्य विषये तत्र चिन्तितं वर्तते। अग्रे तावत् भाष्यकारः भवति जीवत वंश्यं च कुत्सितं गोत्र संज्ञं भवति। जीवत वंश्यं च कुत्सितं गोत्र संज्ञम एव भवति। अर्थात तत्र पौत्रस्य यः पुत्रः सः पितामहस्य तत्र युवापत्यं वर्तते। किन्तु चेत् कुत्सितं तर्हि तस्यापि गोत्र संज्ञा एव भवति। जीववंशं च कुत्सितं गोत्र संज्ञा एव भवति इति वक्तव्यं। गार्ग्यस्त्वमसि जालमो वास्यस्त्वमसि अत्रापि तत्र यः प्रत्ययः भवति फक् प्रत्ययः तत्र भवति। प्रश्नः भवति अत्र कुत्सा कीदृशी का पुनरिह कुत्सा पितृतो लोके व्यपदेशवता अस्वतंत्रेण भवितव्यम्। पितृतः लोके व्यपदेशवता अर्थात पित्रा लोके व्यवहारवान् अस्वतंत्रेण भवितव्यम्। स्वतंत्रेण न भवितव्यम् इत्यर्थः। य इदानीं पितृमान् स्वतन्त्रः भवति स उच्यते गार्ग्यः। यः पितृमान् स्वतन्त्रः उच्यते गार्ग्यः। अतएव गार्ग्यस्त्वमसि जानो वास्यस्त्वमसि जानो न त्वं पितृतः व्यपदेशम् अर्हसि। अर्थात् त्वं पितृतः व्यपदेशं व्यवहार तत्र व्यवहार्यं न भवति। पितृतः व्यपदेशानां गार्ग्याणः इति स्वरूपं वर्तते। पितृतः अर्थात् तत्र पितृपक्षतः तो पितृपक्षः व्यवहारः कः भवति तत्र चतुर्थे तत्र गार्ग्याणः वात्स्यायनः इति भवति। स न स्यात् कथं
तत्र अस्वतन्त्रत्वात् स्वतन्त्रत्वात् यः स्वतन्त्रः भवति अर्थात् यः पितृमान् स्वतन्त्रः भवति स उच्यते गार्ग्यः। स्वतन्त्रः नाम स्वकर्म अनिरतः, स्वकर्मणि स निरतः भवति। अर्थात् यत् पितृादिकर्म वर्तते शास्त्रतया कल्पितम् आचारतः प्राप्तं तस्य ज्ञानं न करोति, तदधीनतया कार्यं न विदधाति, स्वातन्त्र्येण स्वमतेन कार्यं चिन्तयति। एवं भूतः यः कश्चन वर्तते सः तत्र स्वतन्त्रः भवति, सज्जालमः भवति। यश्च अस्वतन्त्रेण कार्यं करोति सः तत्र युवापत्यं कृते तस्य कृते गार्ग्याणः इति प्रयोगः, वात्स्यायन इत्यादि प्रयोगाः भवन्ति। एवं रूपेण एतत् सूत्रस्य व्याख्यानं भगवता भाष्यकारेण विहितम् अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।